शुभ प्रभात, गुड मॉर्निंग। ફરી એકવાર આપ સૌનું સ્વાગત છે આજના લેક્ચરમાં। આપણે 1 થી 10 ચેપ્ટર જે છે એ પૂર્ણ કરી દીધા છે। તેની ફેરબુક આપ સૌએ કમ્પ્લીટ કરી કાઢી હશે। ચેપ્ટરમાં એક્સરસાઇઝની અંદર આપણે સંસ્કૃત ક્વેશ્ચન આન્સર છે એ આવે છે। આ સંસ્કૃત ક્વેશ્ચન આન્સર 4 કે 5 કોઈમાં 3 એવી રીતે હોય છે, પણ ચેપ્ટર આધારિત અમુક ક્વેશ્ચન છે એ આપણે બનાવી શકીએ છીએ, એક્ઝામમાં પૂછાઈ શકે છે। સાથે સાથે એ પણ આપણે જાણીએ કે ભાઈ આન્સર સરખો હોય પણ ક્વેશ્ચન અલગ રીતે પૂછ્યો હોય, અલગ અલગ રીતના પ્રશ્ન દ્વારા વાત કરવામાં આવી હોય, અથવા પ્રશ્ન સરખો લાગે પણ એનો જવાબ છે એ અલગ આવી શકે। તો આ બધા પ્રશ્નો કઈ રીતે પૂછાઈ શકે એ આપણે આજના લેક્ચરમાં જોઈશું। આજે આપણે 1 થી 5 ચેપ્ટર જે છે એના સંસ્કૃત ક્વેશ્ચન આન્સર એ જોઈશું। અમુક ક્વેશ્ચન એવા હશે કે જે એક્સરસાઇઝમાં આવી ગયા હશે અને મોસ્ટ ઓફ એવા હશે કે જે એક્સરસાઇઝના નહીં હોય પણ એ ચેપ્ટરના હશે, બરાબર? તો રેડી? ચાલો શરૂ કરીએ। સંસ્કૃત પ્રશ્નો આપણે ચેપ્ટર વાઇઝ જોઈએ। સૌથી પહેલાં પદ્ય 1। કહ હોતા રત્નધાતમઃ ચ અસ્તિ, અગ્નિઃ હોતા રત્નધાતમઃ ચ અસ્તિ। બીજો ક્વેશ્ચન, કહ વ્રતપતિઃ અસ્તિ, અગ્નિઃ વ્રતપતિ અસ્તિ। થર્ડ ક્વેશ્ચન, ઋષિઃ કિમ વ્રતમ ચરિષ્યતિ, ऋषिः अनृतात् सत्यं प्रति गमनार्थं व्रतं चरिष्यति। क्वेश्चन 4, सामगाः किं कुर्वन्ति, सामगाः सांग पद क्रम उपनिषदेः वेदेः देवं गायन्ति। क्वेश्चन 5, योगिनः कीदृशेन मनसा देवं पश्यन्ति, योगिनः ध्यान अवस्थित तद्गतेन मनसा देवं पश्यन्ति। क्वेश्चन 6, सुर असुर गणाः किं न विदुः, सुर असुर गणाः देवस्य अन्तं न विदुः। क्वेश्चन 7, महोश्चय पदानां किम् एकमात्रं नियन्तृ वर्तते, महोश्चय पदानां परमेशः एकमात्रं नियन्तृ वर्तते।
क्वेश्चन 8 परेषां परं रक्षकाणां च रक्षकं किम् अस्ति? परमेश्वरः परेषां परं रक्षकाणां च रक्षकम् अस्ति। क्वेश्चन 9 कः भवां बोधिपोतरूपः वर्तते? एकः परमेश्वरः एव भवां बोधिपोतरूपः वर्तते। क्वेश्चन 10 यज्ञस्य पुरोहितं कः अस्ति? अग्निः यज्ञस्य पुरोहितम् अस्ति। प्रश्न 11 ऋषिः अग्निं किं कथयति? जवाब ऋषिः अग्निं तस्य व्रतं राध्यतां कथयति। क्वेश्चन 12 शिवः कः कीदृशः च अस्ति? आंसर शिवः शंकरः शिवतरः च अस्ति। क्वेश्चन 13 सांग पद क्रम उपनिषदेः वेदेः के गायन्ति? आंसर सांग पद क्रम उपनिषदेः वेदेः सामगाः गायन्ति। क्वेश्चन 14 ईशः केषाम् एकं गतिः अस्ति? जवाब ईशः प्राणिनाम् एकं गतिः अस्ति। गद्य बीजू चैप्टर 2 क्वेश्चन 1 कीदृशः जातकशिशुः कस्याः समीपं गच्छति? आंसर तृषया पीडितः जातकशिशुः स्वजनन्याः समीपं गच्छति। क्वेश्चन नंबर 2 माता स्वशिशुं किं बोधयति? आंसर माता स्वशिशुं तृषायाः सहनं कृत्वा मेघस्य प्रतीक्षां कर्तुं बोधयति।
क्वेश्चन नंबर 3, मार्गे श्रान्तः चातकशिशुः कुत्र तिष्ठति? आंसर, मार्गे श्रान्तः चातकशिशुः एकस्य कृषकस्य गृहस्य समीपे तिष्ठति। क्वेश्चन नंबर 4, कृषकः कीदृशः आसीत्? जवाब, कृषकः वृद्धः मरणासन्नः च आसीत्। आगळनो क्वेश्चन नंबर 5, सदाशयाः पशवः पक्षिणश्च मानवाः किं कुर्वन्ति? आंसर, सदाशयाः पशवः पक्षिणः च मानवाः स्वकुलाचारं रक्षन्ति। क्वेश्चन 6, वयं तु मेघजलम् एव पिबामः इति कः वदति? आंसर, वयं तु मेघजलम् एव पिबामः इति चातकशिशोः जननी वदति। क्वेश्चन 7, चातकानां कः कुलाचारः? जवाब, चातकाः मेघजलम् एव पिबन्ति, एषः तेषां कुलाचारः। प्रश्न 8, तृषया पीडितः चातकशिशुः किं पातुम् इच्छति? जवाब, तृषया पीडितः चातकशिशुः तडागजलं पातुम् इच्छति। क्वेश्चन नंबर 9, जनन्याः कथनं श्रुत्वा चातकशिशुः किं करोति? आंसर, जनन्याः कथनं श्रुत्वा अपि चातकशिशुः तडागजलं पातुं गच्छति। क्वेश्चन 10, कृषकेण स्वपुत्राय कः उपदेशः दत्तः आसीत्? आंसर, कृषकेण स्वपुत्राय उपदेशः दत्तः आसीत् यत् अन्यस्य धनस्य स्वीकरणम् अस्माकं कुलाचारः न इति। क्वेश्चन 11,
कृषकपुत्रः स्वजनकस्य उपदेशं स्मृत्वा किम् अकरोत्? आंसर: कृषकपुत्रः स्वजनकस्य उपदेशं स्मृत्वा मार्गे प्राप्तं धनस्यूतम् अत्यजत्। क्वेश्चन नंबर 12। चातकमाता कदा संतोषम् अनुभवति? आंसर: स्वकुलाचारः रक्षितव्यः इति विचिन्त्य यदा चातकशिशुः मातरं प्रत्यागच्छति तदा माता संतोषम् अनुभवति। क्वेश्चन नंबर 13। संतुष्टाः चातकमाता शिशवे किं ददाति? आंसर: संतुष्टा चातकमाता शिशवे आशीर्वादं ददाति। गद्य 3 चैप्टर 3 क्वेश्चन 1। मुदग्गरः स्वकीयेन प्रहारेण कं विनाशयति? आंसर: मुदग्गरः स्वकीयेन प्रहारेण घटं विनाशयति। क्वेश्चन 2। दानग्रहणेन कस्य गर्वः शान्तः भविष्यति? आंसर: दानग्रहणेन युवकस्य गर्वः शान्तः भविष्यति। क्वेश्चन नंबर 3। भोजः कस्य देशस्य अधिपतिः आसीत्? जवाब: भोजः मालवदेशस्य अधिपतिः आसीत्। नेक्स्ट क्वेश्चन। कः घटपण्डितः आसीत्? नवागन्तुकः युवकः घटपण्डितः आसीत्। क्वेश्चन नंबर 5। युवकः स्व आत्मनं कं मन्यते स्म? युवकः स्व आत्मानं घटपण्डितं मन्यते स्म। क्वेश्चन 6। सूर्यः कं ग्रसते? सूर्यः राहुं ग्रसते।
चैप्टर 4 क्वेश्चन 1 पूरा काले भारत देश के आसर। आंसर पूरा काले भारत देशे बहवः विश्वविद्यालयाः आसन्। क्वेश्चन नंबर 2 नालंदा विश्वविद्यालयः कस्मिन् राज्ये आसीत्? आंसर नालंदा विश्वविद्यालयः मगध राज्ये आसीत्। क्वेश्चन नंबर 3 वल्लभी विश्वविद्यालये कति विद्यायाः अध्यापनम् अभवत्? आंसर वल्लभी विश्वविद्यालये 18 विद्यायाः अध्यापनम् अभवत्। क्वेश्चन नंबर 4 स्कंदस्वामी कुत्र अवसत्? आंसर स्कंदस्वामी वल्लभी उपनगरे अवसत्। क्वेश्चन 5 वल्लभी विश्वविद्यालये छात्राणां प्रवेशः कथम् अभवत्? आंसर वल्लभी विश्वविद्यालये छात्राणां प्रवेश परीक्षा उत्तीर्य एव अभवत्। आगळ क्वेश्चन नंबर 6 स्कंदस्वामी कः आसीत्? जवाब स्कंदस्वामी ऋग्वेदस्य भाष्यकारः आसीत्। क्वेश्चन नंबर 7 आगम ग्रंथानां लेखबद्धा वाणी का नाम्ना प्रसिद्धा जाता? आंसर आगम ग्रंथानां लेखबद्धा वाणी वल्लभी वाचना नामना प्रसिद्धा जाता। चैप्टर 5 क्वेश्चन 1 चला चले जगति का जीवति? आंसर चला चले जगति कीर्ति ही जीवति। क्वेश्चन नंबर 2 अन्याः जनाः काव्यां पश्यन्ति? आंसर अन्याः जनाः
चक्षुभ्यां पश्यन्ति। क्वेश्चन 3 दुर्जनस्य विषं कुत्र अस्ति? जवाब दुर्जनस्य विषं सर्वांगे अस्ति। क्वेश्चन 4 पाठकानां गुणाः कति सन्ति? आंसर पाठकानां 6 गुणाः सन्ति। क्वेश्चन 5 क्षुधिताय किं देयम्? क्षुधिताय भोजनं देयम्। क्वेश्चन 6 के व्रणम् इच्छन्ति? मक्षिकाः व्रणम् इच्छन्ति। तो આવી રીતે છે એ આપણને ચેપ્ટર આધારિત સંસ્કૃત ક્વેશ્ચન છે એ પૂછી શકાય છે. હજી અમુક પ્રશ્નો જે છે ચેપ્ટરમાંથી એ બની શકે, ક્વેશ્ચન બનાવી શકાય, પૂછી શકાય. આ નમૂના આધારિત અમુક જે ખાસ કહી શકાય એવા પ્રશ્નો છે એ મેં તારવ્યા છે. એટલે તમારા લોકોએ તમારી કોઈ પણ બુક જે તમે રીડ કરવાના હો એવી રીતે યાદ રાખી અને લખી કાઢજો. એને એક્ઝામ પહેલાં ચોક્કસ લર્ન કરી લેજો. આગળ ફરી આપણે જ્યારે નેક્સ્ટ લેક્ચરમાં મળશું ત્યારે ચેપ્ટર 6 to 10 6 થી 10 પાઠના છે એ આ પ્રકારે સંસ્કૃત ક્વેશ્ચન આન્સર છે એ જોઈશું. ત્યાં સુધીમાં આટલા ક્વેશ્ચન આન્સર છે એ તમે લોકો લર્ન કરી કાઢજો. ફરી મળીશું નેક્સ્ટ લેક્ચરમાં. થેન્ક યુ.